महाविद्याकवचम् शृणु देवी प्रवक्ष्यामि कवचं सर्वसिद्धिदाम् आद्याया महाविद्याया सर्वाभीष्टफलप्रदाम् कवचस्य ऋषिर्देवी सदाशिव इति ऋतः छन्दोनुष्टुप्देवता च महाविद्या प्रकीर्तिता धर्मार्थकाममोक्षाणां विनियोगस्य साधने ऐङ्कारः पातु शीर्षे मां कामबीजं तथा हृदि रमाबीजं सदा पातु नाभौ गुह्ये च पादयोः ललाटे सुन्दरी पातु उग्रा मां कण्ठदेशतः भग्मालां सर्वगात्रे लिङ्गे चैतन्यरूपिणी पूर्वे मां पातु वाराही ब्रह्माणि दक्षिणे तथा उत्तरे वैष्णवी पातु चैन्द्राणि पश्चिमे वतु माहेश्वरी चाग्नेया नैऋत्ये कमला तथा वायव्यां पातु कौमारी चामुण्डा ईशकैवतुः इदं कवचमज्ञात्वा महावेद्याञ्च यो जपेत् न फलं जायते तस्य कल्पकोटिशतैरपि। ॐ इति श्रीरुद्रयामले महाविद्याकवचं सम्पूर्णम्।